द्वादश गण परिवेष्टिताय शुक्ल ध्यानाय पवित्राय सर्वाज्ञाय स्वयं भुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रिलोकमय व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीर्याय त्रिलोक वसंकराय सत्य ज्ञानाय ब्राह्मण सत्य ज्ञानाय सत्य ब्राह्मण धनन फल श्रवक श्रविकाय प्रमुख सर्व विनाशनाय घातिकरम विनाशनाय घातिकरम विनाशनाय अभयामं छिन्दे विन्दे विन्दे अतिकामां रतिकामां क्रोधां सर्वोत्सर्गां सर्वविघ्नां सर्वभयां सर्वराजभयां सर्वाग्निभयां सर्वशत्रुभयां सर्वचोरभयां सर्वदुष्टभयां सर्वमृगभयां सर्वचक्रभयां सर्वमन्त्रभयां सर्वसुरोगां सर्वक्षयरोगां सर्वकुष्ठरोगां सर्वक्रूरोगां सर्वमारे सर्वगज्जमारे सर्वाश्यमारे सर्वगोमारे सर्वैश्यमारे सर्वधान्यमारे सर्वरक्षमारे सर्वगुल्यमारे सर्वपत्रमारे सर्वपुष्पमारे सर्वफल्यमारे सर्वराष्ट्रमारे सर्वदेश्यमारे सर्वविश्वमारे सर्वेतानिशाग्निभयं छिन्दे विन्दे विन्दे सर्वेन्द्रिया सर्वमोहिनिया सर्वकष्टका। ओम सुदर्शन महाराज मम चक्र विक्रम तेजो बलि शूरवीर शांतिं कुरु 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 सर्वजनानंदना सर्वभव्यानंदना सर्वगोकुलानंदना सर्वग्राम नगर खेड बंधन बंधन मरण द्वार मुख समानंदना सर्वलोकानंदना सर्वदेशानंदना सर्वयजमानंदना सर्वदुःखानंद पच पच कुट कुट शीघ्रम शीघ्रम उत्सुकं त्रिलोकेषु व्याधिवसनिभर्जितं अभयं स्वस्तिरस्तु विधेयते शिवमस्तु। कुलगोधनधान्य शताज चंद्रप्रभासतोज मल्लिवर्धमान पुष्पं सीतालाभ विश्वज्ञविनाथ पार्कणित्यभ्यो नमो नमः। श्री शांतिरस्तु शिवमस्तु जयोस्तु नित्यं सर्वपुष्टिरस्तु सर्वतुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अभिवृद्धिरस्तु कुलभूधनधान्य सदास्तु श्री शंकर मल्लायु आरोग्येश्वरी अभिवृद्धिरस्तु। ओम ह्रीं अरम नमो संपूर्ण कल्याण मंगल रूप सुषिताय भवतो। ओम नमस्ते भगवते श्रीमते प्रक्षीण दोष कल्मषाय दिव्य तेजो मूर्ताय नमः। श्री शांतिग्राय श्री शांतिनाथाय शांतिग्राय सर्व पाप विनाशनाय सर्व विघ्न विनाशनाय सर्व मृत्यु।